अस्य श्री शुक्रकवचस्तोत्रमहामन्त्रस्य भरद्वाज ऋषिः, अनुष्टुप् छन्दः, भगवान् शुक्रो देवता, अम्बीजं, गं शक्तिः, वं कीलकं। मम शुक्रग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। भा अङ्गुष्ठाभ्यां नमः। भी तर्जनीभ्यां नमः। भू मध्यमाभ्यां नमः। भै अनामिकाभ्यां नमः। भौ कनिष्ठिकाभ्यां नमः। भः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। भां हृदयाय नमः। भी शिरसि स्वाहा। भू शिखायै वषट्। भै कवचाय हुं। भौ नेत्रत्रयाय वौषट्। भः अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। शुक्रं चतुर्भुजं देवम् अक्षमालाकमण्डलुं दण्डहस्तं च वरदं भानुज्वालाङ्गशोभितम्। शुक्लाम्बरं शुक्लमाल्यं शुक्लगन्धानुलेपनं वज्रमाणिक्यभूषाढ्यं किरीटमकुटोज्ज्वलम्। श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं मृणालकुन्देन्दुपयोहिमप्रभं सिताम्बरं स्निग्धवलक्षमालिनं। समस्तशास्त्रश्रुतितत्त्वदर्शिनं ध्यायेत् कविं वाञ्छितवस्तुसम्पदे। कवचं। शिरो मे भार्गवः पातु फालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोत्रे श्रीचन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। रसनामुशना पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु वक्षो योगविदाम्बरः। अक्षमालाधरो रक्षे कुक्षिं मे चक्षुषां करः। कटिं मे पातु विश्वात्मा सक्थिनी सर्वपूजितः। जानुनी तु भृगुः पातु जङ्घे मे महताम्बरः। गुल्फौ गुणनिधिः पातु पादौ मे पाण्डुराम्बरः। सर्वाण्यङ्गानि मे पातु शुक्रः कविरहर्निशम्। य इदं कवचं दिव्यं पठेच्च श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्री शुक्रकवचस्तोत्रमहामन्त्रस्य भरद्वाजर्षिः अनुष्टुप् छन्दः भगवान् शुक्रो देवता अम्बीजं गं शक्तिः वं कीलकं मम शुक्रग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः भा अङ्गुष्ठाभ्यां नमः, भी तर्जनीभ्यां नमः, भू मध्यमाभ्यां नमः, भै अनामिकाभ्यां नमः, भौ कनिष्ठिकाभ्यां नमः, भः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः भां हृदयाय नमः, भी शिरसि स्वाहा, भू शिखायै वषट्, भै कवचाय हुं, भौ नेत्रत्रयाय वौषट्, भः अस्त्राय फट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् शुक्रं चतुर्भुजं देवम् अक्षमालाकमण्डलुं दण्डहस्तं च वरदं भानुज्वालाङ्गशोभितम्। शुक्लाम्बरं शुक्लमाल्यं शुक्लगन्धानुलेपनं वज्रमाणिक्यभूषाढ्यं किरीटमकुटोज्ज्वलम्। श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं मृणालकुन्देन्दुपयोहिमप्रभं सीताम्बरं स्निग्धवलक्षमालिनं। समस्तशास्त्रश्रुतितत्त्वदर्शिनं ध्यायेत् कविं वाञ्छितवस्तुसम्पदे। कवचं शिरो मे भार्गवः पातु फालं पातु ग्रहाधिपः, नेत्रे दैत्यगुरुः पातु श्रोत्रे श्रीचन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः, रसनामुशना पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु वक्षो योगविदाम्बरः, अक्षमालाधरो रक्षे कुक्षिं मे चक्षुषाङ्करः। कटिं मे पातु विश्वात्मा सक्थिनी सर्वपूजितः, जानुनी तु भृगुः पातु जङ्घे मे महताम्बरः। गुल्फौ गुणनिधिः पातु पादौ मे पाण्डुराम्बरः, सर्वाण्यङ्गानि मे पातु शुक्रः कविरहर्निशम्। य इदं कवचं दिव्यं पठेच्च श्रद्धयान्वितः, न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्री शुक्रकवचस्तोत्रमहामन्त्रस्य। भरद्वाज ऋषिः अनुष्टुप् छन्दः भगवान्। शुक्रो देवता अम्बीजं गं शक्तिः वं कीलकं मम शुक्रग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। भा अङ्गुष्ठाभ्यां नमः। भी तर्जनीभ्यां नमः। भू मध्यमाभ्यां नमः। भै अनामिकाभ्यां नमः। भौ कनिष्ठिकाभ्यां नमः। भः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। भां हृदयाय नमः। भी शिरसि स्वाहा। भू शिखायै वषट्। भै कवचाय हुं। भौ नेत्रत्रयाय वौषट्। भः अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। शुक्रं चतुर्भुजं देवम् अक्षमालाकमण्डलुं दण्डहस्तं च वरदं भानुज्वालाङ्गशोभितम्। शुक्लाम्बरं शुक्लमाल्यं शुक्लगन्धानुलेपनं वज्रमाणिक्यभूषाढ्यं किरीटमकुटोज्ज्वलम्। श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं मृणालकुन्देन्दुपयोहिमप्रभं सिताम्बरं स्निग्धवलक्षमालिनं। समस्तशास्त्रश्रुतितत्त्व दर्शिनं ध्यायेत् कविं वाञ्छितवस्तु सम्पदे। कवचं। शिरो मे भार्गवः पातु फालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोत्रे श्रीचन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। रसनामुशना पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु वक्षो योगविदां वरः। अक्षमालाधरो रक्षे कुक्षिं मे चक्षुषां करः। कटिं मे पातु विश्वात्मा सक्थिनी सर्वपूजितः। जानुनी तु भृगुः पातु जङ्घे मे महतां वरः। गुल्फौ गुणनिधिः पातु पादौ मे पाण्डुराम्बरः। सर्वाण्यङ्गानि मे पातु शुक्रः कविरहर्निशम्। य इदं कवचं दिव्यं पठेच्च श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्री शुक्रकवचस्तोत्रमहामन्त्रस्य भरद्वाज ऋषिः। अनुष्टुप्छन्दः भगवान्। शुक्रो देवता अम्बीजं गं शक्तिः वं कीलकं मम शुक्रग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। भा अङ्गुष्ठाभ्यां नमः। भी तर्जनीभ्यां नमः। भू मध्यमाभ्यां नमः। भै अनामिकाभ्यां नमः। भौ कनिष्ठिकाभ्यां नमः। भः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। भां हृदयाय नमः। भी शिरसि स्वाहा। भू शिखायै वषट्। भै कवचाय हुं। भौ नेत्रत्रयाय वौषट्। भः अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। शुक्रं चतुर्भुजं देवम् अक्षमालाकमण्डलुं दण्डहस्तं च वरदं भानुज्वालाङ्गशोभितम्। शुक्लाम्बरं शुक्लमाल्यं शुक्लगन्धानुलेपनं वज्रमाणिक्यभूषाढ्यं किरीटमकुटोज्ज्वलम्। श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं मृणालकुन्देन्दुपयोहिमप्रभं सिताम्बरं स्निग्धवलक्षमालिनं। समस्तशास्त्रश्रुतितत्त्वदर्शिनं ध्यायेत् कविं वाञ्छितवस्तुसम्पदे। कवचं। शिरो मे भार्गवः पातु फालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोत्रे श्रीचन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। रसनामुशना पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु वक्षो योगविदाम्बरः। अक्षमालाधरो रक्षे कुक्षिं मे चक्षुषाङ्करः। कटिं मे पातु विश्वात्मा सक्थिनी सर्वपूजितः। जानुनी तु भृगुः पातु जङ्घे मे महताम्बरः। गुल्फौ गुणनिधिः पातु पादौ मे पाण्डुराम्बरः। सर्वाण्यङ्गानि मे पातु शुक्रः कविरहर्निशम्। य इदं कवचं दिव्यं पठेच्च श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। इति श्रीस्कान्दे महापुराणे शङ्करसंहितायां शुक्रकवचं सम्पूर्णम्।